कालाम्बुधारि ललितोरसिकैटभारेः दराधरे स्फुरति या तटिदङ्गनेव मातुः समः स जगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमादिनि मन्मतेन मय्यापतेत्तदिह मन्दरमीक्षणार्थं मन्दालसञ्च मकरालयकन्यकायाः दध्यादयानुपवनो द्रविणाम्बुधारां मस्मिन् किञ्चन विहङ्गशिशौ विषन्ने दुष्कर्मघर्ममपनीय चिराय धूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोधरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करविष्टरायाः गेर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नादीकनिभाननायै